श्रीमद् वाल्मीकि रामायणं सुंदरकांडं पंचमः सर्गः गगनांगना मारोहति भगवती शीतबाणौ नानाविधान् निच्छरान् निशाचरीश्च विलोकयन्नपि सीताम् अपश्यन् हनुमान् चिन्तां प्रपेदे ततस्समद्यगतम् अंशुमन्तम् ज्योत्स्नावितानं मुहुरुद्वमन्तं तदर्श धीमान् भुवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तम् ददर्श शीतां शुमताभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारु निशाकरस्था हंसो यथा राजपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थन् चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितककुकुद्वानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोर्ध्वशृङ्गः हस्तीव जाम्बूनद बद्धशृङ्गो विभाति चन्द्रः परिपूर्णशृङ्गः विनष्ट शीताम्बुभुपा बुभुषारपङ्को महाग्रहग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मिलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्र तथा प्रकाशो वीरराजचन्द्रः प्रकाशचन्द्रोदय नष्ट दोषः प्रवृद्ध रक्ष पिशिता षदोषः रामाभिरामेरित चित्त दोषः स्वर्ग प्रकाशो भगवान् प्रदोषः तन्त्री स्वरा कर्ण सुखा प्रवृत्ता स्वपन्ति नार्यः पतिभिः सुपृक्ताः नक्तं च राश्चापि तथा प्रवृत्ता निहर्तुमत्यद्भुत अद्यद्भुत रौद्र वृत्ताः मत्त प्रमत्तानि समाकुलानि रताश्वभद्रासन संकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमांस कपिः कुलानि परस्परं चाधिकमाक्षिपन्ति भुजांशपीनादि विक्षिपन्ति मत्त प्रलापा नदी विक्षिपन्ति मत्तानि चान्योन्यमदि क्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि वा चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालबध्यस्तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितश्चापि तथा सुमद्भिः सुसद्भिः रराजवै वीरैश्च विनिश्वसद्भिर् ह्रदा भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्ध दानान् जगदः प्रदानान्
नानाविधानान् रुचिराभिधानान् ददर्श सत्तस्यां पुरियातु दानान् ननन्द दृष्ट्वा स च तान् सुरूपान् नानागुणानात्मगुणा गुणानुरूपान् विद्योतमानान् स च तान् सुरूपान् ददर्श कान् काश्चिच्च पुनर्विरूपान् ततो वराहा सुविशुद्ध भावास्तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पाणेषु च सक्त भावा ददर्श तारा इव सुस्रवभा सुस्रव सुस्वभावाः स्त्रियो ज्वलन्ति स्त्रिपयो अपो अप पयोपगूढा निशीतकाले रमणोपगूढाः ददर्श काशी प्रमदोपगूढा यथा विहङ्ग निहगोपगूढाः विहगोपगूढाः अन्या पुनर्हर्म्यत लोपविष्टास्तत्र प्रियाङ्गे प्रियाङ्के सुसुकोपविष्टाः भर्तुः परा धर्म परा निविष्टा ददर्श धीमान् मदनोपविष्टाः अप्रावृता काञ्चन राजिवर्णाः काश्चित् पराध्या तपनीयवर्णाः पुनश्च काश्चित् छशलक्ष्मवर्णाः कान्तप्रहीना रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता सुमनोभिरामाः गृहेषु हृष्टा परमाभिरामा हरिप्रवीर सददर्श रामाः चन्द्रप्रकाशाश्च हि च वक्त्रमाला वक्रासु पक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्श मालाः शतग्वनदानामिव चारुमालाः नत्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लमिव प्रफुल्लामिव साधु जातां ददर्श तन्वी मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामे क्षणीं तां मदनाभिविष्टां भर्तुर्मनश्रीमदनुप्रविष्टां स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् उष्णार्दिताम् सानुसृताश्रकण्ठीम् पुरावरोर्हौतमनिष्ककण्ठीम् सुजातपक्ष्मामभिरक्तकण्ठीम् वने प्रवृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्रलेखाम् प्रासुप्रदिग्धामिव हेमरेखाम् क्षत प्ररूढामिव वर्णरेखां वायुप्रभुग्रामिव हेमरेखां सीतामपश्यन् मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखोपहत हतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः।